अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। पूर्वस्मिन् पाठे यदस्माभिर्विचारितं तत्र केषाञ्चित् स्पष्टता न सञ्जातेति मन्ये। तस्मात् भूयोऽपि तदधिकृत्य किञ्चित् विचारः प्रवर्त्यते। जडे च प्रमाणप्रयोजनाभावेन अज्ञानानभ्युपगमात् इत्यस्ति। गते पाठे दृष्टम् एतत्। जडे च प्रमाणप्रयोजनाभावेन अज्ञानानभ्युपगमादित्यस्ति। तत्र व्याख्यानरीत्या प्रमाणप्रयोजनाभावेन इत्यस्य अर्थः जडे अज्ञानं वर्तते इत्यत्र प्रमाणं नास्ति। जडे अज्ञानं वर्तते इत्यत्र प्रमाणं नास्ति। अपि च जडे अज्ञानस्य अंगीकारेण किमपि प्रयोजनं नास्ति इत्यर्थः। अत्र प्रमाणप्रयोजनम् इत्यस्य प्रमाणप्रयोजनाभावेन इत्यत्र प्रमाणञ्च प्रयोजनञ्च प्रमाणप्रयोजने तयोरभावः प्रमाणप्रयोजनाभावः इति समासः करणीयः। इत्युक्ते चैतन्ये अज्ञानम् अस्ति इत्यत्र किञ्चित् प्रमाणं वर्तते। श्रुतिप्रमाणम् अपि दृश्यते। यथा व्याख्याने उच्यते आत्मा वा अरे द्रष्टव्यः इत्यादिना आत्मनो दर्शनार्हत्वोक्त्या अज्ञातत्वेन प्रमेयत्वलाभवत् अनात्मनः अज्ञातत्वसूचक प्रमाणस्य अभावः वर्तते। आत्मनि अज्ञानं वर्तते इत्यस्य किं प्रमाणं? शास्त्रे किञ्चित् प्रमाणं दृश्यते। आत्मा वा अरे द्रष्टव्यः इति यद्वचनं वर्तते तेन वचनेन श्रुतार्थापत्या एवं अवगन्तुं शक्यते आत्मनि अज्ञानम् अस्ति इति। यतः आत्मनि अज्ञानमस्ति तत एव श्रुतिः आत्मा द्रष्टव्यः इति वक्ति। यस्य अज्ञानं वर्तते तस्यैव ज्ञानमपेक्षितम् इत्यतः आत्मा वा अरे द्रष्टव्यम् इति वचनम् आत्मनि अज्ञानमस्ति इत्यत्र प्रमाणम् इति व्याख्यानकालैरुच्यते। किन्तु तथा जडे अज्ञानं वर्तते इत्यत्र श्रुतिषु किञ्चित् प्रमाणं न दृश्यते।
इति एकः हेतु अज्ञान अनभ्युपगमे एकः हेतुः तत्र प्रमाणं नास्ति इति। जडे अज्ञानं वर्तते इत्यत्र किमपि प्रमाणं नास्ति इति एकः हेतुः। तत्र अपरः हेतुः प्रयोजनं नास्ति इति, प्रयोजनाभावेन इति अपरः हेतुः। जडत्वादेव अस्वप्रकाशे स्वप्रकाशत्वकृत भानावरणरूप प्रयोजनस्य च अभावेन इत्युक्ते जडः स्वयं अप्रकाशरूपः, तस्मात् तत्र आवारकं किंचित् कल्पनीयं न भवति। चैतन्यस्य स्वप्रकाशत्वात् तस्य आवारकं किंचित् कल्पनीयं भवति। तदैव तन्न ज्ञायते इत्येतत् वक्तुं शक्यते। किन्तु जडः अस्वप्रकाशः, तस्मात् तस्य भान आवरणार्थं तत्र अज्ञानं न कल्पनीयं भवति इति। जडे अज्ञानस्य कल्पने किमपि प्रयोजनं नास्ति। यत्र भानं वर्तते, नाम लोके अपि यत्र प्रकाशः अस्ति प्रायस्तत्रैव आवरणम् अपेक्षितं भवति। यस्मिन् प्रकोष्ठे प्रकाशः एव नास्ति तत्र तस्य आवरणार्थं किंचिन्न अपेक्षितं, तत्तु स्वयमेव न भाति इति तत्र आवरणस्य प्रयोजनं नास्ति इति हेतुद्वयम् उक्तं जडे अज्ञान अनभ्युपगमे। एताभ्यां हेतुभ्यां जडे अज्ञानं न अभ्युपगम्यते। तस्मात् ज्ञानम् अपि वस्तुतः जड विषयकं न भवति इत्यतः प्रत्यक्षादीनामपि प्रामाण्यं जड चैतन्य प्रामाण्यं चिद्विषये एव वर्तते, अद्वितीय चैतन्य मात्र विषये वर्तते इति अभिप्रायः। अग्रे पश्यामः। तदवच्छिन्न चैतन्याज्ञानादेव तत्रापि अज्ञान व्यवहारोपपत्तेः। यदि जडे अज्ञानं न स्वीक्रियते, नाम जडस्य अज्ञान विषयत्वं न स्वीक्रियते, तर्हि घटं न जानामि इति व्यवहारः कथं संगच्छते? घटं न जानामि इति जड विषयक अज्ञानस्य अनुभवः प्रायः अस्माकं भवति। तस्मात् तादृशः व्यवहारः अपि दृश्यते। तत् कथं संगच्छते इति वक्तव्यं भवति। तस्मात् सिद्धान्ती वदति घटं न जानामि इति योऽस्माकं प्रत्ययो भवति, सः वस्तुगत्या घट विषयक अज्ञान विषयको न भवति। घटं न जानामि इत्यनुभवः
घट विषयकम अज्ञानं न प्रत्येति। तत्र वस्तुगत्या अज्ञानं कुत्र अस्ति? अज्ञानं चैतन्ये एव अस्ति। नाम चैतन्य विषयकम एव अज्ञानं भवति, किन्तु तस्य चैतन्यस्य अवच्छेदक रूपेण तत्र घटो वर्तते। चैतन्यं सर्वत्र अस्ति, किन्तु घटे यच्चैतन्यं वर्तते, घट प्रदेशे यच्चैतन्यं वर्तते, तस्य अवच्छेदक रूपेण तत्र घटः अस्ति। तत्र वस्तुगत्या अज्ञानं यद्वर्तते तस्य विषयः घटो न भवति। अज्ञानस्य विषयः घट अवच्छिन्नं चैतन्यं भवति। यदा घटावच्छिन्नं चैतन्यम् अज्ञानम् आवृणोति तदा अस्माकम् अनुभवो भवति घटं न जानामि इति। तदवच्छिन्न चैतन्याज्ञानादेव, नाम जड विषय घटादि अवच्छिन्न चैतन्य अज्ञानादेव घटादिभिः पदार्थैः अवच्छिन्नं यत् चैतन्यं वर्तते तस्य अज्ञानात् एव तत्रापि, नाम जडेषु अपि घटादिषु अपि अज्ञान व्यवहारोपपत्तेः, अज्ञान व्यवहारः उपपद्यते। नाम घटं न जानामि इत्यादि व्यवहारः उपपद्यते। तस्मात् घटं न जानामीति व्यवहार सिद्ध्यर्थं जड विषयकम् अज्ञानं न अभ्युपेयं भवति। जडावच्छिन्न चैतन्य अज्ञानादेव तस्य उपपत्तिर्भवति इत्यभिप्रायः। सर्वप्रमाणानांच अज्ञातज्ञापकत्वेनैव प्रामाण्यात्। सर्वाणि प्रमाणानि तेषां प्रामाण्यं कुत्र वर्तते इत्युक्ते अज्ञातज्ञापकत्वेनैव तेषां प्रामाण्यं भवति। यत् प्रमाणम् अज्ञातं वस्तु ज्ञापयति तदेव प्रमाणम् इति वक्तुं शक्यते। अपि च यज्ञानं येन ज्ञानेन अज्ञातं वस्तु ज्ञायते तज्ज्ञानं प्रमा भवति इति प्रमायाः लक्षणे अज्ञातज्ञापकत्वम् इति कश्चन घटकः अस्माभिः अंगीक्रियते। प्रमा किं भवति? वस्तुगत्या ज्ञानं द्विविधम् इति उच्यते अस्माभिः। ज्ञानं द्विविधं वर्तते, स्मृतिः अनुभवः इति। तर्कसंग्रहादिषु ग्रन्थेषु ज्ञानस्य एवं विभागः कृतो वर्तते। ज्ञानं द्विविधम्, किं स्मृतिः अनुभवः इति। स्मृतिः इत्युक्ते स्मरणं, स्मरणम् अपि ज्ञानमेव भवति। पूर्वं यदनुभूतं तद् यदा स्मरामः
तत् स्मृतिर्भवति, स्मरणम् इत्युच्यते। स्मरणं वा स्मृतिर्वा इत्युच्यते। स्मृतिः अपि ज्ञानमेव भवति। अपरं ज्ञानम् अनुभवः इति। ज्ञानस्य अन्यः विभागः अनुभवः इति। अन्यज्ञानं स्मृतिभिन्नं ज्ञानम् अनुभवः। अत्र अनुभवः इत्युक्ते केवलः प्रत्यक्षः इति न मन्तव्यम्। यद्यज्ञानं स्मृतिभिन्नं भवति तत्सर्वम् अनुभवः इत्युच्यते। सामान्यरीत्या लोके प्रत्यक्षः एव अनुभवशब्देन व्यवह्रियते। मया इदम् अनुभूयते इति। किन्तु शास्त्रे यत् स्मृतिभिन्नं ज्ञानं तत् अनुभवः इत्युच्यते। अनुमानम् अपि अनुभवे एव अन्तर्भवति। तत् प्रत्यक्षमेव भवितव्यम् इति नियमो नास्ति। अनुभवः अपि द्विविधः इत्युच्यते। आदौ ज्ञानं द्वेधा विभक्तं, स्मृतिः अनुभवः इति। ततः परं भूयोऽपि अनुभवः द्वेधा विभज्यते। यथार्थानुभवः अयथार्थानुभवः इति। एकः यथार्थानुभवः। यथार्थानुभवो नाम यादृशो विषयः भवति तस्य तादृशमेव ज्ञानं यथार्थानुभवः इत्युच्यते। यदि मम पुरतः घटो वर्तते तम् अहं यदि घटत्वेनैव जानामि अयं घटः इति, तर्हि सः यथार्थानुभवः इत्युच्यते। यथार्थानुभवः एव वेदान्ते यथार्थानुभवः एव प्रमा इत्यप्युच्यते। यथार्थानुभवः प्रमा। अपरः अनुभवः अयथार्थानुभवः। अयथार्थानुभवः एव भ्रमः इत्युच्यते। मम पुरतः किञ्चित् अन्यद् वर्तते, घटः नास्ति, किञ्चित् अन्यदस्ति, पुस्तकं वर्तते इति मन्यामहे। यदि पुस्तकं वर्तते तर्हि तत् पुस्तकम् अहं घटत्वेन जानामि अयं घटः इति। तदा तादृशः अनुभवः अयथार्थानुभवः इति कथ्यते। अयम् अयथार्थानुभवः एव भ्रमः इत्यपि अभिधीयते। एवं ज्ञानस्य विभागः कृतो वर्तते। तत्र यथार्थानुभवः प्रमायाः लक्षणं किम् इति चेत् तत्र नैयायिकानां लक्षणं वर्तते, यत् तर्कसङ्ग्रहेऽपि द्रष्टुं शक्यते। तद्वति तत्प्रकारकोऽनुभवः प्रमा इति। तद्वति तत्प्रकारकः अनुभवः प्रमा इति प्रमायाः लक्षणम्। तद्वति इत्युक्ते मम पुरतः किञ्चित् वस्तु वर्तते, घटः वर्तते इत्युक्ते
तस्मिन् घटे घटत्वं वर्तते, घटे घटत्वम् अस्ति इत्युक्ते घटः घटत्ववान् इति वक्तुं शक्यते। घटः घटत्ववान्, वस्तुतः घटः घटत्ववान्, घटे घटत्वं वर्तते इत्येतत्तु सत्यम्। यदा अहं तं पश्यामि, तं घटं पश्यामि, तदा मम अनुभवः कीदृशो भवति? घटत्वप्रकारकः अनुभवो भवति। अयं घटः इति मम अनुभवः, मम ज्ञानम्। यदा मम अनुभवः अयं घटः इति भवति, सः अनुभवः घटत्वप्रकारकः अनुभवः इति कथ्यते। कस्यचिदपि ज्ञानस्य कश्चन प्रकारः इत्यस्ति। प्रकारः इत्युक्ते एकस्मिन् विषये कीदृशं विशेषणम् अहं विषयीकरोमि, यद् विशेषणम् एकस्मिन् ज्ञाने भासते, सः तद् विशेषणं प्रकारः इत्युच्यते। यदा घटं जानामि तदा घटत्वप्रकारकः अनुभवः इति सः कथ्यते। प्रकारः इत्युक्ते विशेषणम् इत्यर्थः। अपरम् उदाहरणं वदामि चेत् इतोपि स्पष्टं भविष्यति। किञ्चित् पुष्पं वर्तते, मम पुरतः पुष्पं वर्तते। तत् पुष्पं मया रक्तत्वेन अनुभूयते। रक्तमिदं पुष्पं, लोहितमिदं पुष्पम् इति मया अनुभूयते। तदा लोहितम् इति पुष्पस्य विशेषणं भवति। इत्युक्ते लोहितत्वप्रकारकः अनुभवः तस्मिन् पुष्पे मम भवति। अयं प्रकारः इत्युच्यते। प्रकारः नाम विशेषणम्। अस्मिन् पुस्तके नाम अस्मिन् घटे मया घटत्वप्रकारकः अनुभवः प्राप्तः। यदा अयं घटः इति वदामि तदा तत्र घटत्वं विशेषणत्वेन भाति। अयम् इति पुरतो वर्तमानं वस्तु अयम् इति। तत्र किं विशेषणत्वेन भाति इत्युक्ते घटत्वं तत्र विशेषणत्वेन भाति, प्रकारत्वेन भाति। यदा तस्मिन् पुरतो दृश्यमाने वस्तुनि घटत्वं विशेषणत्वेन भाति, तदा एव अहम् अयं घटः इति वक्तुं शक्नोमि। अयं घटः इत्युक्ते घटत्वविशिष्टं वस्तु अयम् इत्यर्थः। यत् पुरतो दृश्यमानं वस्तु तद् घटत्वविशिष्टं भवति। घटत्वम् इति विशेषणेन विशिष्टं भवति इति तस्य अर्थः। तस्मात् अयं घटः इत्युक्ते यदि घटं दृष्ट्वा अयं घटः इत्यहं वदामि तदा तदुच्यते तद्वति तत्प्रकारकः अनुभवः इति। इत्युक्ते घटत्ववति वस्तुनि इत्युक्ते यस्मिन् वस्तुनि घटत्वं वर्तते तस्मिन् वस्तुनि
मया घटत्वम् अनुभूतम् इति चेत् तादृशं ज्ञानं यथार्थज्ञानं भवति इत्यभिप्रायः। इदानीम् अवगम्यते इति मन्ये। ईदृशः अनुभवः यथार्थानुभवः प्रमा इत्युच्यते। नाम यस्मिन् वस्तुनि यद्विशेषणं वस्तुतः वर्तते तस्मिन् वस्तुनि तादृशं ज्ञानं तादृशः अनुभवः यथार्थज्ञानं प्रमा इत्युच्यते। इदानीम् अयथार्थज्ञानं किं, भ्रमः कः इत्युक्ते तदभाववति तत्प्रकारकः अनुभवः भ्रमः। नाम मम पुरतः पुस्तकं वर्तते, पुस्तके घटत्वं वर्तते वा? पुस्तके घटत्वं नास्ति इत्युक्ते पुस्तकं घटत्व अभाववान् भवति, पुस्तकं घटत्व अभाववद् भवति। तादृशे पुस्तके यदि अहं घटत्वम् अनुभवामि, नाम अयं घटः इति मम ज्ञानं भवति इति चेत् तत्र तदभाववति तत्प्रकारको अनुभवः सञ्जातः इति वक्तुं शक्यते। नाम यत्र घटत्वं नास्ति तत्र मया घटत्वम् अनुभूतम्। ईदृशं ज्ञानम् ईदृशः अनुभवः भ्रमः इत्युच्यते। इदानीं स्पष्टमिति मन्ये। प्रमा भ्रमयोः भेदः इदानीं स्पष्टः इति मन्ये। प्रमा इत्युक्ते तद्वति तत्प्रकारकः अनुभवः। नाम यस्मिन् वस्तुनि यद्विशेषणं वर्तते तस्मिन् वस्तुनि तस्यैव विशेषणस्य अनुभवः प्रमा इत्युच्यते। भ्रमः इत्युक्ते यस्मिन् वस्तुनि यद्विशेषणं नास्ति तस्मिन् तस्य विशेषणस्य अनुभवः भ्रमः इत्युच्यते। इदानीं स्पष्टमिति मन्ये। एवं नैयायिकैः प्रमायाः लक्षणम् उक्तं वर्तते तर्कसङ्ग्रहादिषु। किन्तु अस्माभिर्वेदान्तिभिः प्रमायाः तादृशं लक्षणं नाङ्गीक्रियते। अस्माकं लक्षणं किमित्युक्ते अनधिगतम् अबाधितं ज्ञानं प्रमा इति वेदान्तिनां लक्षणम्। प्रमा इत्युक्ते कीदृशं ज्ञानं प्रमा? यस्य विषयस्य ज्ञानं पूर्वं न आसीत्, नाम यत् पूर्वम् अनधिगतम् आसीत्, यत् पूर्वम् अज्ञातम् आसीत्, तस्य ज्ञानं प्रमा भवति इति प्रमायाः लक्षणस्य एकः अंशः। यत् पूर्वम् अज्ञातमासीत् तस्य ज्ञानं प्रमा इति प्रमायाः लक्षणस्य एकः अंशः। तस्य अपरोऽपि अंशः वक्तव्यो भवति अबाधितम् इति। तज्ज्ञानं यज्ञानं वर्तते, यः अनुभवः वर्तते, यज्ञानं वर्तते तत् अन्येन ज्ञानेन अन्येन प्रमाणेन बाधितं न स्यात्। तादृशं ज्ञानं प्रमा इति अस्माकं प्रमायाः लक्षणम्।
अज्ञातस्य वस्तुनः अबाधितं ज्ञानं प्रमा इति वेदान्तिनां प्रमायाः लक्षणम्। अनवगतम् अबाधितं ज्ञानं प्रमा इति। तस्मात् तदधिकृत्य तदेव आश्रित्य सिद्धान्तिना इदमुच्यते सर्वप्रमाणानां च अज्ञातज्ञापकत्वेनैव प्रामाण्यात्। इत्युक्ते प्रमायाः प्रमात्वं कथं भवति इति चेत् कस्यचित् ज्ञानस्य प्रमात्वं कथं भवति इति चेत् तत्र अज्ञातविषयकत्वम् अपेक्षितं भवति। यत् ज्ञानं यस्य ज्ञानस्य विषयः पूर्वम् अज्ञातम् आसीत् तदेव ज्ञानं प्रमा इति वक्तुं शक्यते। तस्मात् यदि कस्यचित् ज्ञानस्य प्रामाण्यं कदा भवति इति चेत् यदा तस्य विषयः पूर्वम् अज्ञातः आसीत् तदा एव तस्य ज्ञानस्य प्रामाण्यं स्यात्। अज्ञातं किं भवेत्? यत् अज्ञानस्य विषयो भवति तदेव अज्ञातं भवति। सिद्धान्तिना पूर्वमेव उपपादितम् अज्ञानस्य विषयः चैतन्यम् एव भवितुमर्हति। यस्मात् अज्ञानस्य विषयः चैतन्यमेव भवितुमर्हति तस्मात् प्रमायाः अपि विषयः चैतन्यम् एव भवितुमर्हति न जडः इत्येतत् सिद्धं भवति। प्रमालक्षणं विचार्यते चेत् एतत् सिद्धं भवति। तस्मात् सर्वेषां प्रमाणानां प्रामाण्यम् अद्वितीय चैतन्ये एव इत्येतदपि सिद्धं भवति। यस्मात् चैतन्ये एव प्रमाणां प्रामाण्यं तस्मात् यस्मात् चैतन्यस्यैव प्रमाविषयत्वं तस्मात् सर्वेषां प्रमाणानां प्रामाण्यं चैतन्ये एव अस्ति न तु जडे इत्येतत् सिद्धं भवति। इदानीं नैयायिकोक्तं प्रमालक्षणं कुतो नाङ्गीकर्तुं शक्यते इति सिद्धान्ती ब्रूते। यदि नैयायिकानां लक्षणम् अङ्गीक्रियते, किं नैयायिकानां लक्षणं? तद्वति तत्प्रकारकः अनुभवः प्रमा इति। तद्वति तत्प्रकारकं ज्ञानं प्रमा इति नैयायिकानां लक्षणम्। यदि तल्लक्षणं स्वीक्रियते तर्हि अन्यथा स्मृतेरपि तदापत्तिरिति। स्मृतिः अपि प्रमाकोटौ प्रविष्टं भविष्यति। नाम स्मृतौ अपि तद्वति तत्प्रकारकत्वं वर्तते। नाम यः घटः मया ह्यः अनुभूतः इदानीं सः तथैव स्मर्यते, घटत्वविशिष्टम् एव स्मर्यते। इत्युक्ते तद्वति तत्प्रकारकत्वं स्मृतौ अपि आयाति इत्यतः स्मृतेः अपि प्रमात्वं स्यात्। किन्तु स्मृतेः प्रमात्वं नैयायिकैर्वा अन्यैर्वा नेष्यते।
स्मृतिः प्रमा न भवति इत्येव नैयायिकानाम् अन्येषां वादिनामप्यभिप्रायः। तस्मात् स्मृतौ प्रमालक्षणव्यावृत्त्यर्थं प्रमालक्षणे स्मृतिव्यावृत्त्यर्थं तत्र अज्ञातत्वम् अज्ञातविषयकत्वम् अपेक्षितं भवति। तस्मात् पूर्वोक्तम् उपपद्यते इत्यभिप्रायः। एवं वेदान्तेषु सर्वत्र एवंविध विरोधे अयमेव परिहारः। एवं वेदान्तेषु सर्वत्र यदा कश्चित् विरोधः दृश्यते, प्रक्रियासु कश्चित् विरोधः दृश्यते, तदा अयमेव परिहारः। तासु प्रक्रियासु वेदान्तानां प्रामाण्यं नास्ति। तत्तु अद्वितीय ब्रह्म ज्ञापनार्थं साधनत्वेन अभ्युपेतः इति। तत्र विकल्पः अस्माकम् इष्टः एव इत्यभिप्रायः। तस्य यद्यपि विकल्पः अङ्गीक्रियते तथापि अस्माकं हानिर्नास्ति, कोऽपि दोषो नास्ति इत्यर्थः। तदाहुर्वास्तिककारपादाः तदेव नाम प्रक्रियासु विकल्पम् अङ्गीकुर्वन्तः वार्तिककारपादाः एवमाह। यया यया भवेत् पुंसां व्युत्पत्तिः प्रत्यगात्मनि सा सैव प्रक्रिया ज्ञेया साध्वी सा चानवस्थिता इति। यया यया प्रक्रियया नाम आभासवादेन वा प्रतिबिम्बवादेन वा यया कयाचित् प्रक्रियया पुंसां प्रत्यगात्मनि व्युत्पत्तिः स्यात्, पुंसां व्युत्पत्तिः स्यात्, अवगतिः स्यात्, प्रत्यगात्म विषयिका अवगतिः स्यात्। सा सैव प्रक्रिया साध्वी ज्ञेया, सा प्रक्रिया एव साध्वी भवति, सम्यक् भवति, शोभना भवति, सा च अनवस्थिता, सा प्रक्रिया अनवस्थिता भवति। इत्युक्ते स्वांशे तस्य प्रामाण्यं नास्ति। प्रक्रियाणां वेदान्ते उक्तानां प्रक्रियाणां स्वांशे प्रामाण्यं नास्ति। नाम इयमेव प्रक्रिया साध्वी इत्यत्र प्रामाण्यं नास्ति, किन्तु अद्वितीय ब्रह्म प्रतिपादने एव तेषां प्रामाण्यं वर्तते, तत्रैव तेषाम् उपयोगः वर्तते इति। या कापि प्रक्रिया स्वीक्रियते चेदपि तत्र अस्माकं दोषः नास्ति, अस्माकं कापि हानिर्नास्ति। तत्र विकल्पः अस्माकम् इष्टः एव इत्यभिप्रायः। श्रुतितात्पर्यविषयीभूतार्थविरुद्धं च हेयम् एव इति शतशः उद्घोषितम् अस्माभिः, किन्तु यत्किञ्चित् वादिभिरभ्युपगम्यमानं श्रुतितात्पर्यविषयीभूतार्थविरुद्धं नाम श्रुतितात्पर्यविषयीभूतस्य अद्वितीयत्वस्य विरुद्धं यदि किञ्चित् केनचित् उच्यते तर्हि तत् हेयमेव, तत् हेयं, तत् साधनत्वेनापि न स्वीकर्तुं शक्यते।
इति शतशः उद्घोषितम् अस्माभिः। एवम् आचार्यैः न केवलं सिद्धान्तबिन्दौ किन्तु अन्यत्रापि अन्येषु अपि ग्रन्थेषु अद्वैतसिद्ध्यादिषु मधुसूदनसरस्वतीभिः उद्घोषितम् यत्किञ्चित् शास्त्रविरुद्धं तात्पर्यविषयीभूतार्थविरुद्धं दृश्यते तत् हेयमेव इति। किन्तु यत् श्रुतितात्पर्यावगतेः साधनभूतं भवति तत् अस्माभिः उपादेयम् इत्यभिप्रायः। तस्मान्न किञ्चिदेतत्, तस्मात् एतत् न किञ्चित्। न किञ्चित् इत्युक्ते वृथा इत्यर्थः। एतत् इत्युक्ते कीदृशी प्रक्रिया साध्वी, का प्रक्रिया साध्वी, का प्रक्रिया उपादेया, का प्रक्रिया हेया इति ईदृशी चर्चा, ईदृशः आक्षेपः यत् पूर्वपक्षिणा पूर्वमुक्तः एतत् न किञ्चित् नाम वृथा इत्यर्थः। तस्य किमपि प्रयोजनं नास्ति। इयं प्रक्रिया एव साध्वी, इयं प्रक्रिया न साध्वी इति कैश्चिद् वादिभिः अनवरतं विचार्यते, किन्तु तस्य किमपि प्रयोजनं नास्ति। या काचिदपि प्रक्रिया वेदान्तावगमे अद्वितीय ब्रह्मवस्तुवगमे साधनं भवति तत् स्वीकर्तुं शक्यते इत्यर्थः। तदेवं जीवस्य उपाधिना अभिभूतत्वात् संसारोपलब्धिः। इदानीं संक्षेपेण जीवेश्वर भेदोपपत्तिः उच्यते। संक्षेपेण उच्यते यद् एतावत्पर्यन्तं यद् विस्तरेण उक्तम्, अनेकाभिः प्रक्रियाभिः विस्तरेण उक्तं, तदिदानीं संक्षेपतः प्रदर्श्यते। तदेवम् एवं या कापि प्रक्रिया स्वीक्रियते तथापि इदं तु सामान्यं। जीवस्य उपाधिना अभिभूतत्वात्, जीवः उपाधिना अभिभूतस्तिष्ठति नाम उपाधेः वशे तिष्ठति। तस्मात् संसारोपलब्धिः, जीवस्य संसारोपलब्धिर्भवति, जीवः संसारम् अनुभवति। किन्तु परमेश्वरस्य तु उपाधिवशित्वात् सर्वज्ञत्वादिकम् इति सर्वं सम्यक् उपपद्यते व्यवस्था। किन्तु परमेश्वरः ईश्वरः उपाधिवशी भवति, उपाधिः तस्य वशे वर्तते, सः उपाधेः वशे नास्ति, उपाधिस्तस्य वशे वर्तते। इत्यस्मात् तस्य सर्वज्ञत्वादिकं भवति, ईश्वरस्य सर्वज्ञत्वादिकं सिद्ध्यति इति सम्यक् व्यवस्था उपपद्यते। एवं सम्यगेव जीवेश्वर भेद व्यवस्था वेदांतेषु उपपद्यते। उपाधिभेदाभ्युपगमेन, उपाधिकृत भेदाभ्युपगमेन जीवेश्वर भेद व्यवस्था उपपद्यते। यद्यपि वस्तुतः जीवः ईश्वरश्च ब्रह्मस्वरूपम् एव भवति, तथापि उपाधिकृत भेदात् इदं सर्वं सिद्ध्यति इत्यभिप्रायः। एवं जीवेश्वर भेद व्यवस्था एतावत्पर्यन्तम् उपपादिता। इदानीं
मानमेयादि प्रतिकर्म व्यवस्था विषये आक्षेपः क्रियते। ननु भवतु अविद्यावशात् जीवेश्वर विभाग व्यवस्था, अविद्यावशात् नाम अविद्या हेतोः जीवेश्वर विभाग व्यवस्था भवतु इति पूर्वपक्षी चोदयति। इदानीं पूर्वपक्षिणा जीवेश्वर भेद व्यवस्था स्वीकृता, किन्तु भूयोऽपि सः चोदयति मानमेयादि प्रतिकर्म व्यवस्था तु कथम् इति चेत् मानमेयादीनां प्रतिकर्म व्यवस्था नाम विषयं प्रति मानादीनां भेदः अस्माभिरनुभूयते। नाम मया कदाचित् कस्मिंश्चित् समये एकः एव पदार्थः ज्ञायते, तदपि एकेनैव प्रमाणेन ज्ञायते इति ईदृशी व्यवस्था कथम् उपपद्यते इत्येतद् वक्तव्यं भवति। यदि सर्वत्र चैतन्यं वर्तते, सर्वत्र एकमेव चैतन्यं वर्तते, तर्हि सर्वं वस्तु एकस्मिन्नेव काले सर्वैः ज्ञातव्यं स्यात्। नाम ज्ञानम् इत्युक्ते चैतन्येन संयोगः, चैतन्येन यस्य कस्यचित् सम्बन्धो भवति तस्य सर्वस्य प्रकाशनं चैतन्येन क्रियते एव। इत्युक्ते सर्वं सर्वदा ज्ञायते इत्येतत् प्राप्यते। किन्तु अस्माकम् अनुभवः तथा नास्ति। अस्माकम् अनुभवे सर्वं सर्वैः सर्वदा न ज्ञायते। केनचित् प्रमात्रा कस्मिंश्चित् समये केनचित् प्रमाणेन कश्चित् विषयः ज्ञायते इति अस्माकं सर्वेषामप्यनुभवः। अयम् अनुभवः कथम् उपपद्यते इति वक्तव्यं भवति। उच्यते इदानीं प्रतिकर्म व्यवस्था उच्यते। तत्रापि प्रक्रियाभेदः अस्ति, तत् परं पश्यामः। प्रतिकर्म व्यवस्थायाम् अपि प्रक्रियाभेदेन विचार्यते। इदानीं तस्य कृते पूर्वं किञ्चित् उच्यते। दृश्यत्वात् जडत्वात् विनाशित्वाच्च परिच्छिन्ना अपि अविद्या अनिर्वचनीयत्वेन विचारासः आवरण विक्षेप शक्तिद्वयवती सर्वगतं चिदात्मानम् आवृणोति अंगुलिरिव नयन सन्निहिता सूर्यमण्डलम्। दृश्यत्वात् जडत्वात् विनाशित्वाच्च परिच्छिन्ना, अविद्या परिच्छिन्ना भवति। अविद्यायाः परिच्छेदो वर्तते। तस्य हेतुः कः इति चेत् त्रयो हेतवः प्रदर्शिताः। दृश्यत्वात् परिच्छिन्ना। अत्र अनुमानं कर्तुं शक्यते। अविद्या परिच्छिन्ना दृश्यत्वात् घटवत् इति। जडत्वादिति अपरः हेतुः। अविद्या परिच्छिन्ना जडत्वात् घटवत् इति अनुमानम्। तृतीयः हेतुः विनाशित्वादिति। अविद्या परिच्छिन्ना विनाशित्वात् घटवत् इति। एते त्रयः हेतवः अविद्यायाः
परिच्छिन्नत्वं साधयन्ति। अविद्या परिच्छिन्ना इत्येतदस्माभिरनुभवितुं न शक्यते। अन्यस्य परिच्छेदः यथा घटस्य परिच्छेदः अस्माभिः साक्षात् अनुभवितुं शक्यते, किन्तु अविद्या परिच्छिन्ना इत्येतदस्माभिरनुभवितुं न शक्यते। तस्मात् तत्र अनुमानः अपेक्षितो भवति। अविद्या परिच्छिन्ना अनिर्वचनीयत्वेन अविद्या अनिर्वचनीया भवति। सदसद्भ्याम् अनिर्वचनीया। विचारासः या अनिर्वचनीया सा विचारासः भवति। यदा ज्ञानम् उदेति तदा अपगच्छति, तस्मात् विचारासः इत्युच्यते। सेयं भ्रान्तिर्निरालम्बा सर्वन्यायविरोधिनी, विचारं न सहते सा तमो यद्वद्दिवाकरम्। इति वार्तिककारैः क्वचिदुक्तम्। विचारासः इयम् अविद्या आवरणविक्षेपशक्तिद्वयवती। अस्याः अविद्यायाः शक्तिद्वयं वर्तते, आवरणशक्तिः विक्षेपशक्तिः इति। सर्वगतं चिदात्मानम् आवृणोति। यद्यपि अविद्या परिच्छिन्ना तथापि सा अपरिच्छिन्नं सर्वगतं चिदात्मानम् आवृणोति। तत्र दृष्टान्तः अंगुलिरिव नयनसन्निहिता सूर्यमण्डलम्। यथा नयनसन्निहिता अंगुलिः अल्पपरिमाणा अपि महत्परिमाणं सूर्यमण्डलम् आवृणोति इत्येतदस्माकं प्रत्यक्षम्। तथैव अल्पीयसी अविद्या महान्तमात्मानं ब्रह्म आवृणोति इत्येतदुपपद्यते। तत्र चक्षुषः एव आवरणे अंगुलेरप्यभानप्रसंगात्। इदानीं कश्चन चोदयेत्, अंगुलिः सूर्यमण्डलमावृणोति इति कुतो अंगीक्रियते? अंगुलिः चक्षुषः एव आवरणं करोति, चक्षुरेव आवृणोति इति कुतो न वक्तुं शक्यते इति चेत्, तत्र चक्षुषः एव आवरणे यदि अंगुलिः अस्माकं चक्षुः आवृणोति इत्युच्यते, तदा अंगुलेः अपि अभानप्रसंगात् अंगुलेः अपि भानं न स्यात्। कुतः? चक्षुः आवृतं तिष्ठति इत्यतः अंगुलेः अपि भानं न स्यात्। किन्तु यदा अंगुलिं चक्षुषः पुरतः स्थापयामः तदा चक्षुषः भानं भवति, चक्षुः दृश्यते, किन्तु सूर्यमण्डलं न दृश्यते। यदि चक्षुरेव आवृतं तिष्ठति तर्हि अंगुलेरपि भानं न स्यात्। कुतः? चक्षुषः गतिरेव आवृतं भवति इत्यतः। तस्मात् तत्र चक्षुषः आवरणं न भवति, किन्तु सूर्यमण्डलस्य एव आवरणं भवति इत्येतत् सिद्धम्।
अधिष्ठानावरणम् अंतरेण विक्षेपानुपपत्तेश्च अविद्या चैतन्यम् आवृणोति अविद्या चिदात्मानम् आवृणोति इत्यत्र किं प्रमाणम् इति चेत् तत्र अर्थापत्तिरेव प्रमाणम्। कीदृशी अर्थापत्तिः इत्युक्ते आवरणम् अंतरेण विक्षेपानुपपत्तिः। यदि अधिष्ठानावरणं नास्ति तर्हि तत्र विक्षेपः न उपपद्यते। यदि रज्जुसर्पदृष्टान्ते रज्जुः न आवृता तर्हि तत्र सर्पस्य अध्यासः नोपपद्यते। तथैव अत्र यदि छिन्न आवृता तर्हि चिति अचितः अध्यासः उपपादयितुं न शक्यते। तस्मात् चितः आवरणम् अस्ति इत्येतद् अङ्गीकार्यं भवति। अधिष्ठानावरणम् अंतरेण, अधिष्ठानावरणं विना, अंतरेण इत्युक्ते विना इत्यर्थः। विक्षेपानुपपत्तेः, विक्षेपः न उपपद्यते इति अर्थापत्तिः अविद्यायाः चिदावारकत्वे प्रमाणम्। ततः सा पूर्वपूर्वसंस्कार जीवकर्म प्रयुक्ता सती निखिल जगदाकारेण परिणमते। आवरणादूर्ध्वं विक्षेपः भवति। इदानीं विक्षेपः उच्यते। पूर्वम् आवरणम् उक्तमासीत्, इदानीं विक्षेपः उच्यते। अविद्यायां शक्तिद्वयं वर्तते इति पूर्वमेव उक्तमासीत्। आवरणविक्षेप शक्तिद्वयवती इति। तस्याः शक्तेः कार्यम्, आवरणशक्तेः कार्यम् आवरणम्। आवरणशक्तिः इत्युक्ते आवरणे तस्य सामर्थ्यं वर्तते इत्यर्थः। आवरणशक्तेः कार्यं चितः आवरणम्। यत् आवरणं भवति तत् आवरणशक्तेः कार्यम्। इदानीं विक्षेपशक्तेः कार्यमुच्यते, तत् अग्रे पश्यामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। हरिः ओम। श्री गुरुभ्यो नमः। हरिः ओम।